श्रीगुरुभ्यो नमः। ओं नमो भगवते वासुदेवाय। ओं श्रीकृष्णाय परब्रह्मणे नमः। अथ एकचत्वारिंशत्तमं दशकं पूतना शरीरदाहवर्णनं बालकलालेन यशोदादीनाम् आनन्दवर्णनं च। व्रजेश्वरशौरिवचो निशम्य समाव्रतन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित्पदार्थं शरणं गतस्त्वाम्। निशम्य गोपीवचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुठारकृत्तम्। त्वत्पीतपूतस्तनतच्छरीत्रात् समुच्चलन्नुच्चतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो ग्रौल्गुलवोऽथ वेति मतङ्गसङ्गस्य फलन्न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतनामातनुथासु गन्धिम्। चित्रं पिशाच्या न हतः कुमारः चित्रं पुरैवा कथि शौरिणेदम् इति प्रशंसन् किल गोपलोकः भवन्मुखालोकरसेऽन्यमाङ्क्षीत्। दिने दिनेऽथ प्रतिवृद्धलक्ष्मीम् अक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादयि वासुदेव प्रमोदसान्द्रः परितो विरेजे। गृहेषु ते कोमलरूपहासमिथः कथा सङ्कुलिता कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यह मत्यनन्दन्। अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन एह्येहि मामित्युपसार्य पाणि त्वयीश किं न कृतं वधूभिः। भवद्वपुस्पर्शनकौतुकेन करात्मकं गोपवधूजनेन नीतस्वमाताम्रसरोजमाला व्यालं विलोलं तुलामलासीः। निपाययन्ती स्तनमङ्गगं त्वां विलोकयन्ती वदनं हसन्ती दशां यशोदा कथमान्न भेजे सतादृशः पाहि हरे गतान् माम्। नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।